पितृस्तुति ब्रह्मोवाच ओं नमः पित्रे जन्मदात्रे सर्वदेवमयायस सुगदाय प्रसन्नाय सुप्रीदाय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय स नमः सदा सुदोषाय शिवरूपाय ते नमः सदा अपराधक्षमिने सुगाय सुगदाय स दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादीयस्य दर्शनं महाकुरोसकुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिसपितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः बलश्रुतिः इदं स्तोत्रं पितुर्पुण्यं यप्पडेत् प्रयदो नरः प्रत्यगं प्रातरुत्थाय पितृश्राद्धदिनेऽन्विष स्वजन्मदिवसेशाच्च पितुरग्रे स्थितो विवा न तस्य दुर्लभं किञ्चित् सर्वं जदादिवाञ्छितं नानापकर्म कृत्वादि यस्तौ दीपितरं सुतः शत्रुवं प्रवितायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरो नित्यं सर्वकर्माण्यकारयति।